वयं पश्यामः गद्यम् अधिकं पत्रिकाः सन्ति, वृत्तपत्राणि सन्ति, पुस्तकानि सन्ति, वैचारिकपुस्तकानि सन्ति, अनन्तरं जीवनचरितं भवति। तत्सर्वं कथं भवति? गद्यं भवति। क्वचित् काव्यसङ्ग्रहः अस्ति, तत्र पद्यं। तर्हि प्रत्येकं भाषायां गद्यं पद्यं भवति। तत्र अधिकं गद्यं, स्वल्पं पद्यं। पद्यरचनायां प्रयत्नः अपि अधिकः आवश्यकः खलु। सरलतया पद्यरचना न भवति, अतः तत्र प्रयत्नः अधिकः आवश्यकः। एकः विचारः, पुनः विचारस्य कृते उचितशब्दानां चयनं, तत्र ज्ञेयता सर्वम् आवश्यकं, तदा एव तद् पद्यं भवति। किन्तु संस्कृते भवन्तः जानन्ति पद्यसाहित्यम् अतीव विशालं अस्ति। पद्यसाहित्यम् अधिकमस्ति। किं किम् अस्ति पद्यसाहित्ये? काव्यमस्ति, महाकाव्यमस्ति, स्तोत्राणि सन्ति, वेदमन्त्राः सन्ति, सुभाषितानि सन्ति, चम्पूकाव्यानि सन्ति, महाभारतमस्ति। अतः संस्कृतम् इत्युक्ते पद्यम् इति एव जनाः चिन्तयन्ति। तथा पद्यसाहित्यं विशालमस्ति संस्कृते। तत्र एव कतिचन मुक्ताः श्लोकाः सन्ति। मुक्ताः श्लोकाः इत्युक्ते किञ्चित् एकं पद्यं, तस्य पूर्वपद्येन अथवा अनन्तरपद्येन कोऽपि सम्बन्धः नास्ति। स्वतन्त्रं पद्यं, स्वतन्त्रः श्लोकः, तस्य शब्दाः अपि सीमिताः, अर्थः अपि पङ्क्तिद्वये एव पूर्णः भवति। तत्र अस्माकं पूर्वजानां यत् अनुभवस्य सारः सः तत्र भवति। तादृशं यत् पद्यं भवति तत् किं भवति? सुभाषितं। संस्कृतसाहित्ये बहूनि सुभाषितानि सन्ति। भवन्तः जानन्ति खलु, बहूनि सुभाषितानि संस्कृतसाहित्ये सन्ति। सुभाषितानां कश्चन, पुनः सुभाषितानां कः लाभः? तर्हि सुभाषितं यदि वयं पठामः तर्हि तद्यद् अनुभवस्य सारः अस्ति, पद्यसाहित्यस्य एकः लाभः, रचनायां कष्टं किन्तु स्मरणे सरलता। एकं पद्यं स्मरन्ति तर्हि सर्वः विचारः स्मरणे भवति। अनन्तरं कुत्रचित् भाषणसमये वयं पद्यानाम् उपयोगं कुर्मः खलु। विशेषतया संस्कृतजनाः ये संस्कृतं जानन्ति ते जीवनस्य प्रत्येकं प्रसङ्गे कस्यचित् पद्यस्य स्मरणं कुर्वन्ति। यथा महोदयः अहं मिलामि, एकं चित्रं भवति, तर्हि तत्र लिखति सतां सद्भिः सङ्गः कथमपि पुण्येन भवति, एवं लिखन्ति। अतः प्रत्येकं प्रसङ्गेन सम्बद्धं किञ्चित् पद्यं, किञ्चित् सुभाषितं संस्कृतसाहित्ये अस्ति। अस्माकं यथा गुजरातीभाषायां विभिन्नाः सूक्तयः भवन्ति। सूक्तिः सर्वत्र अस्ति, अत्र पद्यरूपेण सूक्तिः अस्ति। वयं निरन्तरं बाल्यकालात् आरभ्य बहवीः सूक्तिः शृणुमः। तासां सूक्तीनां प्रभावः अपि अस्माकं जीवने महान् भवति। तथैव सुभाषितसाहित्यमेतदस्ति। अतः अद्य वयं सप्तमं पाठं पठामः, दशमकक्षायाः पुस्तकमस्ति। तत्र कतिचन सुभाषितानि वयं पठामः। अहम् अत्र फलके एकं सुभाषितं लिखामि।
सदभिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिश्शपथेनापि जले जन्मदिनम् अस्ति जन्मदिनोत्सव एकं तस्य नाम चिन्तितं धाराया सद्भिः तु लीलया प्रोक्तं शिला प्रथम सत्र अत्र भवति लिखितम् अक्षरम् असद्भिः शपथेनापि असद्भिः शपथेन अपि कस्य जन्मदिनं शपथेन अपि असद्भिः शपथेन अपि जले लिखितम् अक्षरम् जले लिखितम् अक्षरम् सद्भिः लीलया प्रोक्तं शिलालिखितम् अक्षरम् असद्भिः शपथेन अपि जले लिखितम् अक्षरम् अतः सद्भिः प्रोक्तम अन्यथा मध्ये स्थापयामः न न सम्यक् इदानीं दास्यति अन्यथा गोल् नास्ति पतनं भविष्यति प्रोक्तं सद्भिः केचन सज्जना केचन असज्जना दुर्जन सज्जनाः दुर्जन प्रोक्तम् उक्तं कथितं सज्जनाः यद् लीलया इत्युक्ते सहजतया आनन्देन सहजभावेन यद् वदन्ति तद् शिला लिखितम् अक्षरम् इव शिला पाषाणखण्ड कश्चन विशालः प्रस्तरः शिला शिलायां लिखितं शिलायां लेखनं सरलं न शिलायां लेखनं तु कठिनं किन्तु शिलायां यदि किमपि लेखनं भवति तर्हि तद् लेखनं सरलतया न अपगच्छति एवं प्रकारेण तस्य लेखनस्य इदानीं फलके यदस्ति तस्य लेखनस्य वयम् एवं मार्जनं कर्तुं शक्नुमः किन्तु शिलायां यदि लेखनं भवति तस्य मार्जनं सरलतया न भवति अतः शिलायां यदि किमपि लिखामः तर्हि दीर्घकालपर्यन्तं तद् न अपगच्छति भवन्तः पश्यन्तु प्राचीनकाले अशोकसम्राट् तस्य समये किमपि शिलायां लिखितं तत् इतोपि अद्य उपलब्धम् अतः शिलालिखितम् अक्षरं चिरस्थायी भवति दीर्घकालपर्यन्तं भवति तर्हि तथा भवति शिलालिखितम् अक्षरं तर्हि कोऽपि सज्जनः यस्य हृदयम् अत्यन्तं स्वच्छमस्ति यस्य चरितं बहु उत्तमम् अस्ति तादृशः जनः सज्जनः तर्हि सज्जनः यत् लीलया वदति आनन्देन वदति सहजतया वदति तदपि शिलालिखितम् अक्षरम् इव यथा शिलालिखितम् अक्षरं भवेत् तथा चिरस्थायी भवति
किन्तु यः असज्जनः दुर्जनः भवति दुष्टः भवति यस्य हेतुः उत्तमः नास्ति कस्यापि हानिं कर्तुम् इच्छति तादृशः जनः असज्जनः तर्हि यः असज्जनः अस्ति दुर्जनः अस्ति सः बहुधा न अहं शपथं स्वीकरोमि इतः परम् अहं मावा न खादामि व्यसनं न करोमि इति बहु क्वचित् उत्साहः भवति अन्तः हृदये वदति शपथपूर्वकमपि वदति तर्हि अपि तत् जले लिखितम् अक्षरम् इव भवति अहं व्यसनं त्यक्तवान् कदा त्यक्तवान् बस् प्रातःकाले एव अतः मध्याह्नानन्तरं पुनः खादामि पुनः शपथं करोमि पुनः खादामि पुनः शपथं करोमि एवम् अतः जले वयम् अक्षरं लिखामः तर्हि तत् बहु दीर्घकालपर्यन्तं न भवति वस्तुतः लेखन समनन्तरमेव तद् अक्षरं विलीनं भवति खलु तर्हि जले अक्षरं तु क्षणमात्रमपि न तिष्ठति अतः तथैव असज्जनानां दुर्जनानां शब्दाः भवन्ति तेषां किमपि मूल्यं नास्ति ते नश्वराः भवन्ति सज्जनानां वचनं तु चिरस्थायी भवति किन्तु दुर्जनानां वचनं नश्वरं भवति शीघ्रं नाशं गच्छति अतः एतस्य वयम् एकं वाक्यं कुर्मः एतेषां शब्दानाम् भिन्नप्रकारेण वयं योजनां कुर्मः सद्भिः किञ्चित् अक्षरं लघु भवति क्षम्यताम् लीलया प्रोक्तम् अक्षरम् तत्र अक्षरम् इति शब्दः अस्ति खलु अक्षरं तद्वयम् अग्रे आनयामः सद्भिः लीलया प्रोक्तम् अक्षरं शिला लिखितम् इव अक्षरम् अक्षरम् इव भवति सद्भिः लीलया प्रोक्तम् अक्षरं शिलालिखितम् अक्षरम् इव भवति असद्भिः अत्र एकः संयोजकः आगच्छति तु इति शब्दः तु इत्यस्य किन्तु इति अर्थः तु किन्तु असद्भिः शपथेन अपि असद्भिः शपथेन अपि प्रोक्तम् अक्षरं जले लिखितम् अक्षरम् इव भवति सद्भिः लीलया सहजतया प्रोक्तम् उक्तम् अक्षरं शिलालिखितम् अक्षरम् इव भवति किन्तु असद्भिः शपथेन अपि शपथं वयं जानीमः संकल्पः कश्चन शपथेन अपि प्रोक्तम् अक्षरं जले लिखितम् अक्षरम् इव भवति एतस्य तात्पर्यं सज्जनः यद् वदति तस्य उपरि सहजतया वयं विश्वासं कर्तुं शक्नुमः किन्तु दुर्जनः यद् वदति तस्य उपरि कदापि विश्वासं कर्तुं वयं न शक्नुमः तर्हि भवन्तः एतस्य सुभाषितस्य अर्थं ज्ञातवन्तः अस्तु वयम् एतत् सुभाषितं कण्ठस्थं कुर्मः अहं वदामि अनन्तरं भवन्तः वदन्तु सद्भिस्तु लीलया प्रोक्तम्
सद्भिस्तु लीलया प्रोक्तम् शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् सद्भिस्तु लीलया प्रोक्तम् शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् सद्भिस्तु लीलया प्रोक्तम् शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् इदानीं कोऽपि वदति कः वदति रवि महोदय भवान् वदतु सद्भिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् उत्तमम् उत्तमम् महोदय भवान् वदतु सद्भिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् अस्तु इदानीम् अहं मार्जयामि सुभाषितं पुस्तके अपि अस्ति इदानीम् अपठित्वा कस्यापि कण्ठस्थमस्ति कोऽपि वदति किशोर भाई भवान् वदतु सद्भिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम् बहु सुन्दर उत्तमम् अस्तु अग्रिमं पद्यं पठामः सेवि अभ्यो फलच्छाया समन्वितः यदि यदि दैवात् फलं नास्ति छाया केन निवार्यते छाया येन निवार्यते सेवितव्यो महावृक्षः फलच्छाया समन्वितः यदि दैवात् फलं नास्ति छाया येन निवार्यते सेवितव्यो महावृक्षः सेवितव्यः महावृक्षः सेवितव्यः महावृक्षः फलच्छाया समन्वितः फल छाया समन्वितः यदि दैवात् फलं नास्ति छाया केन निवार्यते तर्हि सुभाषितकारः सेवितव्यः इत्युक्ते आश्रयणीयः आश्रयः कर्तव्यः कीदृशस्य वृक्षस्य आश्रयः कर्तव्यः महावृक्षस्य आश्रयः कर्तव्यः महावृक्षः विशालः वृक्षः विशालस्य वृक्षस्य आश्रयं करोतु इति सुभाषितकारः वदति विशालस्य वृक्षस्य आश्रयं करोतु कः वृक्षः विशालः वृक्षः इति वयं वक्तुं शक्नुमः यः फल छाया समन्वितः भवति समन्वितः युक्तः फलैः युक्तः छायया युक्तः फलैः छायया च युक्तः यः वृक्षः भवति यस्य छाया अधिका अस्ति अधिक भूमौ पतति तादृशं यत्र नैकाः शाखाः सन्ति नैकानि पर्णानि सन्ति तादृशः यः घनः वृक्षः अस्ति तस्य छाया सर्वत्र प्रसरति भूमौ तर्हि तादृशछायायुक्तः वृक्षः पुनश्च फलयुक्तः वृक्षः यः भवति तस्य आश्रयणं वयं कुर्मः तेन कः लाभः इति
इति चेत् सा वदति यदि दैवात् फलं नास्ति चिन्तयतु वृक्षे फलं नास्ति दूरतः कोऽपि पान्थः कोऽपि यात्रिकः आगच्छति चलति तदानीं यात्रा बहु दीर्घा अस्ति मार्गे सा श्रान्तः भवति तस्य शरीरे पीडा भवति अङ्गेषु पीडा भवति पादे पीडा भवति सः श्रान्तः भवति तदानीं सः चिन्तयति इदानीं तु कः समयः 11:00 सूर्यः मस्तके अस्ति उष्णता अधिका अस्ति भवतु अहं कस्यचित् वृक्षस्य अधः विश्रामं करोमि अनन्तरम् अग्रे गच्छामि सः वृक्षस्य अन्वेषणं करोति सः पश्यति कोऽपि वृक्षः अस्ति वा मार्गे एवं पश्यति तर्हि वृक्षाः तु नैके भवन्ति सः तत्र चयनं करोति एषः वृक्षः एतस्य वृक्षस्य छाया नास्ति अस्य वृक्षस्य अधः अहं विश्रामं न करोमि कोऽपि विशालः वृक्षः अस्ति वा एवं सः अन्वेषणं करोति तर्हि यदा सः विशालं वृक्षं पश्यति सः चिन्तयति सः वृक्षः उत्तमः अहम् एतस्य वृक्षस्य अधः विश्रामं करोमि यदि तत्र फलानि स्युः तर्हि किञ्चित् उदरपूर्तिमपि करोमि किन्तु यदि फलानि न स्युः तर्हि छाया तु अवश्यमस्ति अहं द्रष्टुं शक्नोमि दूरतः उत्तमा छाया अस्ति एतस्य वृक्षस्य अतः तादृशवृक्षस्य चयनं सः करोति अतः अत्र वदति यदि दैवात् फलं नास्ति सः यात्रिकः दूरतः पश्यति खलु अतः फलस्य तु तथा अनुमानं न भवति किन्तु छायां सः द्रष्टुं शक्नोति अतः सः चिन्तयति एषः वृक्षः उत्तमः अनन्तरं तत्र गच्छति क्वचित् फलं भवति उत्तमं क्वचित् न भवति तर्हि अपि छाया तु अवश्यं प्राप्यते सा छायां तु अवश्यं प्राप्नोति अतः सेवितव्यः महापुरुषः फलच्छाया समन्वितः पूर्वतनकाले एवं यात्रिकाः चलित्वा गच्छन्ति स्म इदानीं तु विभिन्नानि वाहनानि सन्ति किन्तु तथापि क्वचित् लघु अन्तरं भवति तदा चलित्वा वयं गच्छामः बहु आतपः भवति तर्हि वयं चिन्तयामः वृक्षेषु अधः अहं चलामि तर्हि मम मस्तके सूर्यस्य तापः न पतति अतः वृक्षस्य अन्वेषणं वयम् इदानीमपि कुर्मः अत्र वृक्षस्य तु केवलम् उपलक्षणमस्ति यथा सा यात्रा अस्ति तथैव जीवनयात्रा अपि अस्ति जीवनयात्रायामपि बहूनि दुःखानि भवन्ति बहवः शत्रवः भवन्ति अनेके जनाः विरोधं कुर्वन्ति केचन तादृशापि भवन्ति विना कारणं पीडादाने अपि तेषां सुखं तादृशाः जनाः अपि भवन्ति सर्वेषां जीवने तर्हि पीडां ददति तर्हि वयं किं कुर्मः पीडायाः वयं सहनं कुर्मः किन्तु कदाचित् श्रान्तिः भवति तदा किं करणीयं तर्हि कोऽपि महापुरुषः महावृक्षसदृशः महापुरुषः भवति कोऽपि गुरुः भवति उत्तमः अथवा कोऽपि ग्रन्थः भवति उत्तमः ग्रन्थः उत्तमं पुस्तकं तस्य छाया अपेक्षिता भवति तस्य आश्रयः आवश्यकः भवति तत्र कञ्चित् कालं वयं गच्छामः पुनः अग्रे यात्रां कर्तुं प्रेरणां वयं प्राप्नुमः अतः तादृशः कोऽपि उत्तमः ग्रन्थः अथवा उत्तमः पुरुषः एव यथा मार्गयात्रायां महावृक्षः तथा जीवनयात्रायां महापुरुषः यदा महापुरुषस्य समीपं वयं गच्छामः सः कमपि उपदेशं ददाति स्नेहं करोति केचन तादृशाः भवन्ति विना कारणं स्नेहं कुर्वन्ति तादृशाः जनाः अकारणकारुणिकाः स्वार्थं विना करुणां कुर्वन्ति प्रीतिं कुर्वन्ति तादृशः कोऽपि अस्माकं गृहे पिता पितामहः अथवा सम्बन्धी भवति अथवा कोऽपि गुरुः भवति तस्य समीपं वयं तादृशसमये गच्छामः अतः यदा जीवने श्रान्तिः भवति तदा वयं कदापि कुमार्गस्य आश्रयणं न कुर्मः आशां न त्यजामः मम जीवने तु सर्वे कष्टं ददति मम कोऽपि मित्रं नास्ति अहं यत् करोमि तत् सर्वम् असमीचीनं भवति
मम शालायाम् अङ्काः अपि न्यूनाः भवन्ति, शिक्षकाः कुप्यन्ति, तदानीं वयम् आशां न त्यजामः। वयं किं कुर्मः, कस्यचित् बुद्धिमतः जनस्य समीपं गच्छामः, सः अस्माकं कृते आश्रयं ददाति, आश्वासनं ददाति, स्नेहं ददाति, सा एव छाया, शीतला छाया अस्ति। तर्हि मार्गे महावृक्षः, जीवनयात्रायां महापुरुषः सेवितव्यः, इत्युक्ते महापुरुषस्य आश्रयः कर्तव्यः इति सुभाषितस्य अर्थः। भवन्तः अर्थं ज्ञातवन्तः? आम्। अस्तु, तर्हि इदानीं वयम् एतं सुभाषितं कण्ठस्थं कुर्मः। तर्हि भवन्तः मम अनन्तरं वदन्तु। सेवितव्यो महावृक्षः, सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, यदि दैवात् फलं नास्ति, छाया केन निवार्यते, छाया केन निवार्यते। सेवितव्यो महावृक्षः, सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, यदि दैवात् फलं नास्ति, छाया केन निवार्यते, छाया केन निवार्यते। सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। इदानीं कोऽपि प्रयत्नं करोति? हाँ महोदय। सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। सम्यक्। हाँ ध्रुवील महोदय वदतु। सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। उत्तमम्। राजेश महोदय, अहं मार्जनं करोमि, भवान् स्वयं वदतु। सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। सम्यक्, उत्तमम्। हाँ भगवन्। सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। अस्तु, उत्तमम्। इदानीम् अग्रिमं सुभाषितं वयं सेवितव्यो महावृक्षः, फलच्छाया समन्वितः, यदि दैवात् फलं नास्ति, छाया केन निवार्यते। अस्तु, आरोप्यते शिलाशैले। शिलाशैले यत्नेन महता यथा। आरोप्यते शिलाशैले यत्नेन महता यथा, निपात्यते क्षणेन। निपात्यते क्षणेनाथः तथात्मा गुणदोषयोः। आत्मा गुण अपलोड करते हैं अपलोड अन्य एक कॉपी तरफ अपलोड करते हैं अपलोड वीडियो आरोप्यते शिलाशैले यत्नेन महता यथा, निपात्यते क्षणेनाथः तथात्मा गुणदोषयोः। तर्हि क्षणे
क्षणेनाधः क्षणेन तथात्मा तथा आत्मा गुणदोषयोः अत्र एकम् उदाहरणमस्ति एकं तत्र यथा तथा इति वाक्यमस्ति तर्हि यथा वाक्यं यथा येन प्रकारेण यथा तथा एवं वाक्यमस्ति येन प्रकारेण तेन प्रकारेण यथा तथा तर्हि शैले इत्युक्ते पर्वते शैले शिला महता यत्नेन आरोप्यते शैले पर्वते शिला महाप्रस्तरः कोऽपि विशालः प्रस्तरः अस्ति तस्य आरोपणं स्थापनं यदि शैले करणीयं पर्वते करणीयं तर्हि तत् सरलं न सामान्य भूमौ अपि भारयुक्ता शिला अस्ति इतः तत्र यदि नेतुम् इच्छामः बहु प्रयत्नः आवश्यकः पुनः यदि एवमस्ति प्रवणः मार्गः तर्हि तत्र उपरि नयनं तु इतोपि कष्टम् अतः यथा शैले शिला महता यत्नेन आरोप्यते तथा गुणदोषयोः आत्मा अस्ति तथा एवञ्च क्षणेन अधः क्षणेन तत्र इतोपि अस्ति यथा शिला महता यत्नेन शैले निपात्यते आरोप्यते किन्तु क्षणेन अधः निपात्यते क्षणेन अधः निपात्यते शिलां यदि पर्वतस्य उपरि नेतुम् इच्छन्ति तर्हि बहु कष्टं महान् यत्नः किन्तु शिलायाः निपातनम् अधः क्षेपणं पर्वते शिला अस्ति भवान् शिलाम् अधः आनेतुम् इच्छति तर्हि तत्तु बहु सरलं तत्र किमपि न करोतु हस्ते अपि न गृह्णातु केवलमेव नोदनं करोति तर्हि सा शिला स्वयमेव क्षणेन अधः आगच्छति तथा गुणः अपि कीदृशः अस्ति शिलासतु यथा शैले शिलायाः आरोपणं कष्टाय अस्ति तथैव जीवने गुणस्य आरोपणं बहु कष्टाय अस्ति क्लेशाय अस्ति एकः कोऽपि उत्तमः गुणः तस्य जीवने गुणस्य विषये भाषणं सरलं किन्तु जीवने आरोपणं कठिनं यथा पर्वते शिलायाः स्थापनं कठिनं तथा एव जीवने गुणस्य आनयनं कठिनं किन्तु दोषस्य आनयनं यथा शिलायाः अधः पातनं क्षणेन भवति तथा दोषः तु जीवने क्षणेन आगच्छति इति तात्पर्यं तथा गुण दोषयोः आत्मा स्वभाव गुणदोषयोः आत्मा भवति गुणदोषयोः आत्मा भवति इत्युक्ते शैले शिला महता यत्नेन आरोप्यते जीवने गुणः महता
यत्नेन आरोप्यते शैले किमुच्यते क्षणेन शिला अधः निपात्यते तथैव क्षणेन दोषः शरीरे आगच्छति इति अर्थः। तर्हि जीवने गुणः यत्नेन आरोप्यते एवञ्च जीवने दोषः क्षणेन आगच्छति इति सुभाषितस्य अर्थः अस्ति। तर्हि भवन्तः सुभाषितस्य अर्थं ज्ञातवन्तः? आम्। के गुणाः सन्ति? यथा समयपालनम् एकः गुणः। तर्हि समयपालनं सर्वे कुर्वन्ति? कोऽपि अत्र एवमस्ति न महोदय अहं तु समयपालनं न करोमि, अहं तु बहु अलसः। भवतां शिक्षकः तादृशः केषाञ्चन स्वभावः 11:15 वर्गः अस्ति तर्हि सः 11:15 उत्तिष्ठति इदानीं अहं गच्छामि। केचन तथा भवन्ति अन्य अनेके उत्तमाः गुणाः किन्तु समयपालनं नास्ति। एकः प्रसङ्गः अस्ति एका शाला तत्र एकः उत्तमः शिक्षकः शालायां तादृश अद्वितीय शिक्षकः अन्यः नास्ति किन्तु तस्य दुर्गुणः सः समयेन न आगच्छति। 7:00 शाला भवति सः सपाद 7:00 आगच्छति। छात्राणां पुरतः कीदृशः आदर्शः भवति? अतः आचार्यः बहुवारं वदति किन्तु गुणस्य आरोपणं तु महता यत्नेन भवति। सः अपि प्रयत्नं करोति सज्जनः किन्तु तत् सरलं नास्ति। सः सपाद 7:00 एव आगच्छति। आचार्यः चिन्तयति भवतु वयं शालायाः समयं परिवर्तयामः। सः वदति शालायाम् इतः परं शाला सपाद 7:00 आरब्धा भविष्यति। द्वितीयदिने शिक्षकः 7:30 समयेन तस्य कष्टं नास्ति किन्तु समयपालनस्य स्वभावः नास्ति। एवं गुणस्य आरोपणं बहु कष्टं किन्तु दोषः आगच्छतु भोः किञ्चित् एवं कुर्मः कापि हानिः नास्ति। दोषाः के सन्ति? दुर्व्यसनं दोषः, उत्तमानां सङ्गतिः अपि कश्चित् दोषः। अन्य के दोषाः सन्ति? असत्यभाषणं दोषः अस्ति। तर्हि असत्यभाषणं सहजं, सत्यभाषणं कष्टम् अस्ति। तर्हि एतत् सुभाषितमस्ति। भवन्तः सुभाषितं ज्ञातवन्तः। इदानीं वयं सुभाषितं कण्ठस्थं कुर्मः। आरोप्यते शिलाशैले यत्नेन महता यथा निपात्यते क्षणेनाथः तथात्मा गुणदोषयो आरोप्यते शिलाशैले यत्नेन महता यथा निपात्यते क्षणेनाथः तथात्मा गुणदोषयो आरोप्यते शिलाशैले यत्नेन महता यथा निपात्यते क्षणेनाथः तथात्मा गुणदोषयो इदानीं वदन्तु। आरोप्यते शिलाशैले यत्नेन महता यथा निपात्यते क्षणेनादः तथात्मा गुणदोषयो। उत्तमम्। इदानीम् अदृष्ट्वा कः वदति? अदृष्ट्वा भावेश महोदय अस्तु। आरोप्यते शिलाशैले यत्नेन महता यथा निपात्यते क्षणेनादः तथात्मा गुणदोषयोः। उत्तमम्। अग्रिमं सुभाषितं चञ्चल मनुष्यस्य विषये अस्ति। केचन स्थिराः स्थिरमतयः यस्य मतिः स्थिरा, केचन चञ्चला नाम अस्ति अत्र किन्तु मनः अन्यत्र अस्ति। सत्यं तादृशः चञ्चला। तर्हि सः किं वदति? क्षणे रुष्ट
क्षणे रुष्टः क्षणे तुष्टः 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 क्षणे क्षणे अव्यवस्थितचित्तस्य प्रसादोऽपि प्रसादः अपि प्रसादोऽपि भयङ्करः रोषः कोपः क्रोधः रुष्टः कुपितः रुष्टः इत्यस्य कुपितः तर्हि क्षणे रुष्टः क्षणे तुष्टः तुष्टः सन्तुष्टः प्रसन्नः आनन्दितः केचन जनाः एकेन क्षणेन कुपिताः भवन्ति अस्माकम् अनुकूलं किञ्चित् न भवति अनुक्षणं कोपः क्षणे तुष्टः किञ्चित् अनुकूलं भवति तर्हि अनुक्षणं सः प्रसन्नः तर्हि दुष्टः तुष्टः क्षणे क्षणे एकस्मिन् क्षणे रुष्टः अन्यस्मिन् क्षणे तुष्टः क्षणे रुष्टः क्षणे तुष्टः रुष्टः तुष्टः क्षणे क्षणे तादृशः का भवति अव्यवस्थितचित्तः चित्तं मनः व्यवस्थितः स्थिरः अव्यवस्थितः न स्थिरः तर्हि यस्य चित्तं इत्युक्ते यस्य मनः अस्थिरम् अस्ति अव्यवस्थितम् अस्ति सः जनः अव्यवस्थितचित्तः यस्य चित्तम् अव्यवस्थितम् अस्ति सः अव्यवस्थितचित्तः जनः तर्हि अव्यवस्थितचित्ताः ये जनाः भवन्ति अथवा अव्यवस्थितचित्तः यः जनः भवति सः तादृशः क्षणे रुष्टः क्षणे तुष्टः तर्हि तादृशः क्वचित् प्रसन्नः भवति तदा तस्य प्रसन्नतापि भयं ददाति अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः तस्य प्रसादः प्रसन्नता अपि भयं जनयति वयं पश्यामः खलु तत् बहूनि चलच्चित्राणि भवन्ति पुराणे पात्राणि तत्र खलनायकाः भवन्ति ते बहुधा हास्यं कुर्वन्तः भवन्ति किन्तु तद् हास्यं भयङ्करं हास्यं जानन्ति रावणः यदा हसति तर्हि सर्वे कम्पमानाः भवन्ति ओ एषः हसति उत्तमम् इति भावः न भवति कोऽपि सज्जनः हसति तर्हि अस्माकं बहु सन्तोषः भवति वयं काञ्चित् मूर्तिं पश्यामः अत्र पश्यन्तु एतस्य अब्दुल् कलामस्य चित्रमस्ति तत्र स्मितं भवति किञ्चित् तर्हि तद् दृष्ट्वा अत्र पश्यन्तु गान्धी महाभागाः हसति तर्हि अस्माकं प्रसन्नता अस्ति किन्तु रावणस्य हास्यं भवति तर्हि वयं प्रसन्नाः न भवामः किमर्थं तद् हास्यमपि भयं जनयति एषः अस्मिन् क्षणे हसति अग्रिमे क्षणे मां खादिष्यति वयं न जानीमः तादृश अव्यवस्थितचित्तः तर्हि अव्यवस्थितचित्तस्य प्रसन्नता अपि भयङ्करी भवति यथा नॉर्थ कोरिया देशस्य किम जोंग मूवी मध्ये गब्बर तस्य प्रसादोऽपि नामैव तथा तस्य हास्यम् आनन्दं न जनयति मध्यमम् अन्तरं रक्षणीयं सः तस्य बहु प्रसन्नतार्थमपि यत्नः न करणीयः बहु तस्य पीडनमपि न करणीयम् अन्तरं स्थापनीयं यथा यः अक्षरधाम्नि यमराजस्य यमराजस्य प्रचलितमासीत्
यमराजस्य हास्यम् इत्युक्ते मृत्योः आमन्त्रणं। प्रायः नवरात्रि अनन्तरं या सूचयति भवतः स्वास्थ्यं रक्षतु, खादतु, चायं पिबतु, प्रभातं पिबतु, किमपि पीडा अस्ति चेत् डाइक्लोफेनिक् सोडियं खादतु, पीडा अस्ति सः कथयति मम पीडा नास्ति, न ततोपि पुदिना एकं चायं पिबतु इत्यादिकं न किमपि नास्ति। अधुना यावत् दीपावलिः नागच्छति तावत्पर्यन्तं स्वच्छता करणीया। पीडा अस्ति इति न कथनीयं। एतत् सत्यं। पत्नी यदा बहु प्रसन्ना भवति तदा चिन्तनीयं ससुरः आगमिष्यति। तस्य उपायः अस्ति अत्र। संग्रह सर्वात्मना हेय सत्य त्यक्तुं न शक्यते स सद्भिः स कर्तव्य साधु संगो हि वेदे। અત્યારે હું એ પીડા અનુભવી રહ્યો છું. अस्तु तर्हि एषः सुभाषितस्य सन्देशः। वयं सुभाषितं कण्ठस्थं कुर्मः। क्षणे रुष्टः क्षणे तुष्टः, क्षणे रुष्टः क्षणे तुष्टः, रुष्टः तुष्टः क्षणे क्षणे, रुष्टः तुष्टः क्षणे क्षणे, अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः, प्रसादोऽपि भयङ्करः। एकं वयं कुर्मः। तस्य विसर्गस्य स्थाने विसर्गस्य स्थाने सकारं वयं वदामः। अत्र नास्ति किन्तु वयं तथा अभ्यासं कुर्मः। क्षणे रुष्टः क्षणे तुष्टः, क्षणे रुष्टः क्षणे तुष्टः, रुष्टस्तुष्टः क्षणे क्षणे, रुष्टस्तुष्टः क्षणे क्षणे, अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः, प्रसादोऽपि भयङ्करः। क्षणे रुष्टः क्षणे तुष्टः, क्षणे रुष्टः क्षणे तुष्टः, रुष्टस्तुष्टः क्षणे क्षणे, रुष्टस्तुष्टः क्षणे क्षणे, अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः, प्रसादोऽपि भयङ्करः। एवं इतोपि एकं सुभाषितं वयं पठामः। एतत् सुभाषितम् अतीव सुन्दरमस्ति। सर्वाणि सुभाषितानि सुन्दराणि, तत्रापि एतत् बहु सुन्दरम्। दशमं कक्षायामस्ति। सुभाषित कुसुमानि परीक्ष्यते। वेदन पाप तथा चतुर्भिः पुरुषः परीक्षते। तथा चतुर्भिः पुरुषः परीक्षते गुणेन शीलेन श्रुतेन शीलेन यथा चतुर्भिः कनकं परीक्ष्यते निघर्षण छेदन ताप ताडनैः, तथा चतुर्भिः पुरुषः परीक्ष्यते श्रुतेन शीलेन गुणेन परीक्ष्यते। परीक्षणं क्रियते। जनाः परीक्षणं कुर्वन्ति। जनाः कस्य परीक्षणं कुर्वन्ति? कनकस्य परीक्षणं। कनकं परीक्ष्यते इत्युक्ते जनाः कनकस्य परीक्षणं कुर्वन्ति। कनकं सुवर्णं।
जनाः सुवर्णस्य परीक्षणं कुर्वन्ति। सुवर्णः सामान्यः धातुः न, अत्यन्तं मूल्यवत् अस्ति। अतः यदा सुवर्णकारस्य आपणं कोऽपि गच्छति, 1 किलोमितं सुवर्णं ददातु, एवं न भवति, स्वल्पं। पुनः तत्र किञ्चित् मिश्रणं भवति चेत् धनस्य नाशः, स्वल्पं सुवर्णं बहु अधिकं मूल्यम्। अतः सुवर्णस्य सम्यक् परीक्षणं भवति। तर्हि कथं सुवर्णस्य परीक्षणं भवति? एतत् सुवर्णं समीचीनमस्ति, शुद्धमस्ति अथवा नास्ति इति परीक्षणं भवति। तर्हि परीक्षणस्य प्रकाराः के? तर्हि सुभाषितकारः वदति परीक्षणस्य 4 प्रकाराः। चतुर्विधं, यथा 4 प्रकारैः कनकं परीक्षणं। कनकस्य परीक्षणं 4 प्रकारैः भवति। के 4 प्रकाराः? निगर्षणम्, एवं घर्षणं कुर्वन्ति। घर्षणं यदा कुर्वन्ति तदनन्तरमपि तस्य कान्तिः, तस्य या तस्य शोभा अस्ति सा न्यूना भवति अथवा पश्यन्ति, निगर्षणं कुर्वन्ति। पुनः छेदनं कुर्वन्ति, छेदनेन अपि पश्यन्ति एतत् सुवर्णं कथमस्ति, छिन्नं सतपि प्रकाशते वा। यदि किमपि कोऽपि खण्डः अस्ति तस्य उपरि केवलं सुवर्णस्य वर्णः छेदनानन्तरं ज्ञातुं शक्यते, अन्तः किमपि भिन्नमस्ति। अतः छेदनं भवति। पुनः तापनं भवति। यदा सुवर्णम् अग्नौ स्थापयति सुवर्णं कृष्णं तु न भवति, तस्य वर्णपरिवर्तनं तु न भवति, तस्य वर्णः इतोपि तेजस्वी भवति। तादृशमस्ति। तर्हि एतत् शुद्धं सुवर्णं। तर्हि निगर्षणं, छेदनं, तापनं, ताडनमपि कुर्वन्ति। ताडनेन अपि पश्यन्ति यद् एतस्य भङ्गः तु न भवति, लघु लघु खण्डाः तु न भवति, एवं पश्यन्ति। तर्हि सुवर्णपरीक्षायाः 4 प्रकाराः। निगर्षणं भवति, छेदनं भवति, तापनं भवति, ताडनं भवति। तेन सुवर्णस्य खेदः नास्ति, सुवर्णस्य दुःखं नास्ति। एतेन परीक्षणेन सुवर्णस्य कान्तिः इतोपि अधिका भवति। एवमेव पुरुषस्यपि परीक्षणं भवति। जीवनं काचित् परीक्षा एव अस्ति। तर्हि यदा दुःखम् आगच्छति वयं भीताः भवामः। सुभाषितकारः वदति दुःखेन भीतः न भवतु, तत् दुःखं तु भवतः परीक्षा अस्ति। यदा पुरतः विभिन्नपरिस्थितिः भवति तदा दिग्विजयमहोदयः कथम् आचरति इति ईश्वरः द्रष्टुम् इच्छति। अतः ईश्वरः परीक्षां करोति, किमपि दुःखं प्रेषयति। एतत् दुःखमस्ति, एषा परिस्थितिः अस्ति, अत्र देवानन्द महोदयः किं करोति, चलतु पश्यामः इति ईश्वरस्य कुतूहलमस्ति। अतः ईश्वरः दुःखं प्रेषयति, किन्तु वस्तुतः पीडनं तस्य हेतुः नास्ति, तस्य हेतुः अस्ति परीक्षणम्। एतस्य चरितं कीदृशमस्ति इति ईश्वरः द्रष्टुम् इच्छति। अतः विभिन्नदुःखानि प्रेषयति। अतः पुरुषस्यपि निरन्तरं जीवने परीक्षा भवति। यः दुःखं सोढ्वा अपि इतोपि उत्साही भवति सः उत्तमः पुरुषः, मूल्यवत् चरितं तस्य। यः दुःखात् भीतः भवति सः हीनः जनः। अतः दुःखं तु अस्माकं गुणानां वर्धनार्थम् अस्ति इति वयं चिन्तयामः। अतः 4 पुरुषस्य परीक्षा भवति। पुरुषस्य 4 परीक्षाः सन्ति। एकं पुरुषस्य श्रुतं। श्रुतम् इत्युक्ते ज्ञानं। श्रुतशब्दस्य अर्थः अस्ति ज्ञानम्। अस्माकं ज्ञानस्य परम्परा अस्ति, श्रुतिपरम्परा अस्ति, वेदः श्रुतिः अस्ति। अतः श्रुतशब्दस्य अर्थः ज्ञानं। द्वितीयमस्ति शीलं। शीलम् इत्युक्ते चरितं। जनस्य चरितं कीदृशमस्ति, चरितं न चरित्रं, तस्य चरित्रं कीदृशमस्ति, तस्य परीक्षा चरित्रेण भवति। अनन्तरमस्ति श्रुतं, शीलं, गुणः। केवलं ज्ञानं पर्याप्तं न। ज्ञानं यदि गुणे परिणतं भवति, परिवर्तनं भवति, परिवर्तितं भवति, एवम् अस्माकं चरित्रे प्रविशति, तदा तस्य मूल्यमस्ति। अतः गुणः केवलं गुणः अपि पर्याप्तः न। तस्य ज्ञानस्य, तस्य गुणस्य यदा कर्मणि क्रियायां परिणतिः भवति, गुणानुरूपां क्रियामपि यः करोति सः श्रेष्ठः जनः अस्ति। अतः
वयम् उत्तमगुणान् जीवने स्वीकुर्मः, ज्ञानं स्वीकुर्मः, उत्तमचरित्रस्य रक्षणं कुर्मः निरन्तरम्, एवञ्च उत्तमानि कार्याणि कुर्मः, तदा अस्माकमपि मूल्यं सुवर्णसदृशं भवति इति सुभाषितकारः वदति। अस्तु, एकवारमेव वदामः, अनन्तरं पूर्णं कुर्मः। यथा चतुर्भिः कनकं परीक्ष्यते, यथा चतुर्भिः कनकं परीक्ष्यते, हर्षणच्छेदनतापताडनैः, हर्षणच्छेदनतापताडनैः, चतुर्भिः पुरुषः परीक्ष्यते, तथा चतुर्भिः पुरुषः परीक्ष्यते, श्रुतेन शीलेन गुणेन कर्मणा, श्रुतेन शीलेन गुणेन कर्मणा, चतुर्भिः कनकं परीक्ष्यते, यथा चतुर्भिः कनकं परीक्ष्यते, घर्षणच्छेदनतापताडनैः, घर्षणच्छेदनतापताडनैः, चतुर्भिः पुरुषः परीक्ष्यते, तथा चतुर्भिः पुरुषः परीक्ष्यते, तेन शीलेन गुणेन कर्मणा, श्रुतेन शीलेन गुणेन कर्मणा। अस्तु, इदानीं कतिचन प्रश्नाः अहं पृच्छामि। धर्मेन्द्र महोदय, भवान् वदतु, अहमेकं प्रश्नं पृच्छामि। सद्भिः लीलया प्रोक्तं कीदृशमक्षरं भवति? सद्भिः लीलया प्रोक्तं शिलालिखितमक्षरं भवति। उत्तमम्। एवञ्च महोदय, भवान् वदतु, असद्भिः प्रोक्तम् अक्षरं कीदृशं भवति? सद्भिः प्रोक्तम् अक्षरं जले जलवत्, जले लिखितम् अक्षरं जले लिखित अक्षरम् इव भवति। सुन्दरम्। नीरज भगिनी, भवती वदतु, महता यत्नेन शिला कुत्र आरोप्यते? शिलायाः आरोपणं कुत्र भवति? शैले आरोप्यते। महता यत्नेन शिला शैले आरोप्यते। एवञ्च शिलायाः आरोपणं इत्युक्ते पर्वते शिलायाः आरोपणं, जीवने कस्य आरोपणम् इव भवति? जीवने गुणाः गुणानाम् आरोपणम् इव भवति। समीचीनम्। नील महोदय, भवान् वदतु, अव्यवस्थितचित्तस्य प्रसादः अपि कीदृशः? अव्यवस्थितचित्तस्य प्रसादः भयङ्करः। प्रसादः अपि भयङ्करः। अस्तु, उत्तमम्। इदानीं भवन्तः एतानि सुभाषितानि कण्ठस्थानि कुर्वन्तु। पुनः यदा श्वः कक्षा भविष्यति तदा इतोपि सुभाषितानां सङ्ग्रहणं कृत्वा आगच्छति। एतादृशम् अन्यत् किमपि सुभाषितं यदि कुत्रापि पुस्तके अथवा भवतां माता पिता कोऽपि जानाति तर्हि तादृशसुभाषितस्य सङ्ग्रहणं कृत्वा आगच्छति। एषा कक्षा अत्रैव पूर्णा भवति। धन्यवादः।